श्रुतिस्मृति पुराणानाम् आलयम् करुणालयम् नमामि भगवत्पाद शंकरम् लोकशंकरम्। अपार करुणा सिंधुं ज्ञानदं शांतरूपिणं श्रीचंद्रशेखर गुरुं प्रणमामि मुदान्वहम्। श्री गुरुभ्यो नमः। हरिः ओम्। शुचिन्नस्तोमग्निष्ण्यथद्वृत्रम् उभावामिन्द्राग्नि प्रचर्षणिभ्यः आवृत्रहनागीर्भिर्विप्रः ब्रह्मणस्पते त्वमस्य यन्ता सूक्तस्य बोधितनयम् च जिन्व विश्वम् तद्भद्रम् यदवन्ति देवाः बृहद्वदेम विदधे सुवीराः सगीको सत्येभिः सखिभिः सुतद्भिः गोधाय संविधनसैरदत्तत् ब्रह्मणस्पतिर्वृषभिर्वराहैः धर्मस्वेदेभिर्द्रविणम् व्यानट् ब्रह्मणस्पतेरभवद्यथा वशम् सत्यो मन्युर्महि कर्मा करिष्यतः योगा उदादत्सदिवे विचा भजते महीवरीतिः शवसा सरत्पृथक् इन्धानो अग्निम् वनवद्वनुष्यतः कृतब्रह्मा शोषभद्रातः व्ययते जातेन जातमधिसत्प्रसृगुंसते यय्यय्यजम् गृणुते ब्रह्मणस्पतिः ब्रह्मणस्पते सुयमस्य विश्वः रायस्यामरथ्यो विवस्वतः वीरेषु वीरागुम् उपबृन्धिनस्त्वम् यदीशानो ब्रह्मणा वेशि मे हवम् स युज्जनेन स विशास जन्मना स पुत्रैर्वाजम् भरते धनानृभिः देवानायः पितरमाविवासति श्रद्धामना हविषा ब्रह्मणस्पतिम् यास्ते पूषण्णावो अन्तः शुक्रन्ते अन्यत् पूषे मा आशाः प्रपथे पथामजनिष्ठपूषा प्रपथे दिवः प्रपथे पृथिव्याः उभे अभिप्रियतमे सधस्थे आचपराच चरति प्रजानन् कोशा सुबन्धर्दिव आपृथिव्याः इडस्पतिर्मघवादस्मवर्चाः तन्देवासो अदतु सूर्यायै कामेन कृतम् तव सग्गस्वंसम् अजाश्वः पशुभा वाजपस्त्यः दिगञ्जिन्वो विश्वे भुवने अर्पितः अष्ट्राम् पोषा शिथिरामुद्वरीवृजते। ॐ